नमस्ते वार्ता संस्कृतं प्रति स्वागतम् यमत्र रश्मि आदौ प्रमुखवार्ताः News headlines brought to you by KMCT Group of Institutions. भूत्वा भारतीय प्रधानमन्त्री साङ्केतिकलोके नवीनेतिहासं विरचतु नरेन्द्रमोदी इन्स्टाग्रामे 10 कोट्यधिकं सानुयात्रिकाः वर्तमान आद्य लोकनेता अभवत् 4 दिनेषु 40 लक्षं स्मदिभाः अभवन् देहली संघर्षस्य प्राथमिक विचारणा प्रतिवेदनस्य संहरणं नाचरेत इति आवश्यकम् उन्नायन्ति रक्षकाणां परिवाराः नीतिप्रापणाय शीर्षन्यायालयं सम्प्रार्थयिष्यति सीजेपी अत्याचारीन् प्रति नियमक्रमान् स्वीकुरुताम् राजस्थान वङ्गराज्यं च विद्यार्थी प्रक्षोभेषु नियमोल्लङ्घनं न कुर्यात् नियमलङ्घकेभ्यः आनुकूल्यता नास्ति इति शीर्षन्यायालयस्य मुख्य न्यायाधिपः सूर्यकान्त् सुरक्षासेनां प्रति प्रवृत्तानि आक्रमणानि परिशोधयिष्यति स्वतन्त्र अन्वेषणसमितिं रूपीकृतः न्यायालयः वार्ताः विस्तरेण इरान् राष्ट्रस्य आवश्यानुसारं समाधानचर्चाः पुनरारम्भयतीति US प्रेसिडेण्ट् डोनाल्ड् ट्रम्प् शान्तिधारणा प्राबल्ये नागच्छति चेत् आक्रमणम् अनुवर्तयति इति ट्रम्प् विज्ञापयत् समये एव इरान् नौपतनानाम् उपरोधं वर्धयत् अमेरिका इरानेन साकं शान्तिधारणायाः चर्चां स्थिरीकरोति डोनाल्ड् ट्रम्पः चर्चायाः आरम्भम् इरानस्य अभ्यर्थनानुसारमिति अमेरिकायाः राष्ट्रपतिः अवदत् शान्तिधारणायां न आगच्छति चेत् शक्तमाक्रमणं भविष्यति इति चेतावनीं सः अदात् The people said, please don't shoot last night, the night before, 2 nights. Don't do it. We're having good talks. So we'll see what happens. I think there's a good chance that something could happen. And if it does, good. If it doesn't, we go back to doing what we were doing 2 days ago. 4 दिनानि यावत् अमेरिका इरानं विरुद्धम् आक्रमणं नाचरति अमेरिका इरानं विरुद्धं 13 दिनानि निरन्तरम् आक्रमणम् अकरोत् समानसमये इरानस्य नौपतनोपरि उपरोधं वर्धयति अमेरिका इरान् नौपतने आगत 17 नावाः एतावताः पुनःप्रेषिताः इति केन्द्रकमाण्ड् स्थिरीकरोत् सैनिकप्रक्रमस्य भागतया नावाद्वयोः प्रयाणं कर्तुं नानुमितमिति अमेरिकायाः केन्द्रकमाण्ड् प्रास्थौत् वार्तादलं जनम् भारतस्य भूतपूर्व राष्ट्रपति डॉक्टर APJ अब्दुल कलामस्य स्मरणार्थं कोच्याम् अनुस्मरणकार्यक्रमाः संघाटयत् पेरुम्बावूर प्रगति अकादम्यां कार्यक्रमाः सम्पन्नाः समारोहस्य अङ्गतया छात्राणां व्यक्तित्वविकासाय प्रयोजनकरं 20 दिनात्मक विविधकार्याणि आयोजितानि सन्ति विट्बी कनाडायां सम्पन्नं नाट्यसमुद्गमः दि रैसिंग् कार्यक्रमः भारतीयशास्त्रीयनृत्यकलायाः विस्मयकरम् आघोषं समभवत् 40 नर्तकाः भरतनाट्यादि परम्परागत भारतीयनृत्यरूपाणि अवतरितवन्तः उत्तर अमेरिकायाः प्रशस्त भरतनाट्यं नर्तकी वर्णा सन्दीपस्य नृत्यं प्रधान आकर्षणं जातम् कनेडियन् भारतीयसमूहे शास्त्रीयकलारूपाणि परिपोषयन् मातृका जाता नाट्यसमुद्गमः दि रैसिंग् गुरुवायूर संस्कृत अकादम्याः संस्कृत संगमं संस्कृत सेवारत्न पुरस्कार समर्पणं च सम्पन्नं जनं दृश्यवाहिन्याः वार्ता संस्कृतम् अवतारक डॉक्टर अश्वती विजयः संस्कृत सेवारत्न पुरस्कारेण सम्मानिता जाता संस्कृतं भारतीय विज्ञानस्य भण्डागारमस्ति शास्त्रं पठितुं संस्कृतज्ञानम् आवश्यकमिति डॉक्टर N बिजुकुमारः उक्तवान् गुरुवायूर संस्कृत अकादम्याः संस्कृतसङ्गमः तथा संस्कृतसेवारत्न पुरस्कार समर्पण कार्यक्रमं समुद्घाट्य भाषणमकरोत् महाशयः गुरुवायूरस्य पूर्वमुख्य अर्चकः श्री KM अच्युतन् नम्बूदिरि महाभागः दीपप्रज्वाल्य कार्यक्रमम् उद्घाटयत् कार्यक्रमस्य अध्यक्षता गुरुवायूर संस्कृत अकादम्याः अध्यक्षः पोण्डिचेरी NIT डीन् डॉक्टर हरिगोविन्दन् VP महोदयः निर्वहत् महर्षि पाणिनि विश्वविद्यालयस्य पूर्वकुलपतिः डॉक्टर CG विजयकुमारः महोदयः डॉक्टर N अश्वती विजयन् महोदयायै संस्कृत सेवारत्न पुरस्कारं समर्पयत्
ഡോക്ടർ SN മഹാബാബു, റിജേഷ് പുളിക്കൽ, IP രാമചന്ദ്രൻ, അനൂപ് V, ഡോക്ടർ P പത്മനാഭൻ ഗുരുവായൂർ च ഭാഷണം कृतवन्तः। दशमी उच्चमाध्यमिक अबाकस् परीक्षासु उच्चविजयं प्राप्तान् छात्रान् अकाडेमी पुरस्कारान् समर्पयन्। वार्तादलं जनं। देहल्यां प्रवृत्तपरदूषणीदल अत्याचाराणि आसूत्रितानि सन्तीति प्रमाणितानि। संघर्षं प्रवृत्तेषु दिनेषु जन्तर् मन्तरे 73,80,000 पातकिनः अधिष्ठन्तः इति देहली रक्षकगणं व्यक्तयति। अत्याधुनिक फेशियल् रेकग्निशन् साङ्केतिकविद्यामुपयुज्य आसीत् पातकीन् अभिजानात्। छात्रप्रतिषेधानां छायायां भारतराजधान्याम् अत्याचारप्रसरणाय पादकीसङ्घानाम् आसूत्रणं देहली रक्षकगणम् अभिज्ञातम्। मासस्य अस्य 25 दिनाङ्कपर्यन्तं जान्तर् मन्दिर परिसरप्रदेशेषु च प्रवृत्त संघर्षे 73,800 यावत् पादकिनः भागम् अगृह्णातीति देहली रक्षकगणं स्थिरीकरोत्। छायाग्रहणी दृश्यानि AI अधिष्ठित फेशियल् रेकग्निशन् सिस्टम् च उपयुज्य देहली रक्षकगणं पादकीन् अभिजानात्। निहनं, वधयत्नं, लैंगिक अतिक्रमं, पोस्को अभियोगादिषु पादकावल्याम् अङ्गभूताः समराङ्गणमागतवन्तः। जान्तर् मन्दिरे देहल्यां च प्रवृत्तेषु अत्याचारघटनासु सुरक्षा उद्योगस्थानाम् आक्रमणे च एतेषां भागते यथा परिशोधयति रक्षकगणम्। शान्तिपूर्णप्रतिषेधमिति व्याजेन आगतेषु अक्रमपश्चात्तलं वर्तमानपादकिनः कथं मिश्रिताः जाताः इति विषये दुरूहता वर्तते। पादकीन् उपयुज्य राजधान्यां विध्वंसकप्रवर्तनानि कृत्वा सर्वकारविरुद्धवातावरणविधानाय विदेशीय भारत विरुद्धशक्त्यः प्रयत्नं कृतवन्तः वेति अन्वेषणसंस्थाः निरीक्षयन्ति। भविष्यदिनेषु पादकीन् केन्द्रीकृत्य आसेधाः भवितुमर्हति। वार्तादलं जनम्। देहली संघर्षस्य प्राथमिक विचारणा प्रतिवेदनस्य संहरणं विरुध्य रक्षकानां पारिवारिकाः रङ्गे प्रविष्टाः अभवन्। नीतिप्रापणाय शीर्षन्यायालयं परिदेवयतीति परीक्षितानां रक्षकानां परिवाराः असूचयन्। समये एव CJP अत्याचारिणां बन्धनाय राजस्थाने रक्षकाः प्रयतन्ते। परदूषणी प्रतिषेधकाले माध्यमप्रवर्तकान् आक्रमणं कृतान् बन्धनं कुर्यादिति आवश्यम् उन्नाय पश्चिमवङ्गराज्ये च प्रतिषेधं प्रचलति। विद्यार्थिप्रक्षोभेषु नियमलङ्घनं कृतेभ्यः अनुकूलता नास्ति इति शीर्षन्यायालयं मुख्यन्यायाधिपः सूर्यकान्त प्रास्तौत्। दूषकेभ्यः संरक्षणं न विधाति। सुरक्षासेनां प्रति प्रवृत्तानि आक्रमणानि परिशोधयितुं शीर्षन्यायालयः स्वतन्त्र अन्वेषणसमितिम् आयोजयिष्यति। पातकी पश्चात्तलरहित छात्राणां संरक्षणाय बालानां विमोचनाय च न्यायालयः विज्ञापनम् अकरोत्। CJP संघर्षस्य परिदेवनेषु अस्ति निर्णायकविधिप्रस्तावः प्रवृत्तः। प्रकृत्यै दोषकराणि प्लास्टिक उत्पन्नानि पुनर्निर्माणं कृत्वा नूतनवस्त्राणि विनिर्माति छात्राः। इरिङ्गालकुडा सेण्ट् जोसेफ्स् कलालयस्य छात्राः सन्ति विभिन्नम् आशयं याथार्थ्यम् अकुर्वन्। कोस्ट्यूम् एण्ड् फैशन् डिसैनिङ्ग् विभागस्य आभिमुख्ये ऋतु 2026 कार्यक्रमे प्लास्टिक् रीसैक्लिङ्ग् प्रमेयं स्वीकृत्य सङ्घाटितं फैशन् शो श्रद्धेयं जातम्। आपणाद् वस्तूनां क्रीत प्लास्टिक् आवरणानि, तण्डुलगोण्यः, टार्पोलिन् पत्राणि, कूप्यानां पीठकानि इत्यादि वस्तूनि मनोहरवस्त्रमिव परिवर्तनं कुर्वन्ति प्ररचना छात्राः। परिस्थितिसंरक्षणम् आधारीकृत्य निर्मितवस्त्राणि धृत्वा छात्राः रैम्प् वाक् कृत्वा करताडनं प्राप्तवन्तः। गतवर्षे अयोमलं प्रगतवर्षे रज्जुं च प्रमेयं कृत्वा छात्राभिः कृत फैशन् शो बहुश्रद्धेयं जातमासीत्। प्लास्टिक अवकराणां दोषफलमधिकृत्य जनान् अवबोधनं, मालिन्यानां सर्गात्मकरीत्या परिवर्तनम् इत्यादि सन्देशाः समारोहद्वारा अदात्। विद्यार्थीनां कलात्मक उत्कृष्टता, साङ्केतिक वैदग्ध्यं, सामूह्य प्रतिबद्धता च समानरूपेण प्रकाशनं कृत फैशन् शो प्रेक्षकाणाम् उत्तमप्रतिकरणं प्राप्तः। वार्तादलं जनम्। वार्ता संस्कृतमत्र संवद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।